श्रीगुरुभ्यो नमः हरिः ॐ येन कुंसौ श्रवसाय जिन्वति यथ विश्वमृतसो देवयानन्तिर्मानुषाः पर्यश्वन्नयन्ति अत्रापोष्णप्रथमो भाग एति यज्ञम् देवेभ्यः प्रतिवेदयन्नजः होताधर्युरापजा अग्निबिन्धोऽग्रामघ्रापवृतशक्तिस्तासु विप्रः येन यज्ञेन स्फरम् कृतेन स्विष्टेन वक्षणाप्रणद्धम् योपभ्रस्ता उदये योपवाहाश्च शालय्ये अश्वयोपाय दक्षति ये चार्वदे पतनगो सम्फलन्तितो देशामभिगोर्तिर्णयन्वतो उपवप्रागात् सुमन्मेधाय मन्मदेवा नामाशा उपवेदपृष्ठः अन्वेनम् विप्रादशया मदन्ति देवानाम् पुष्टे च कृमासुबन्धम् यद्वाजिनो नाम सन्दानमर्वतो यासीदसञ्ज्ञारशनारज्जरस्य यद्वाघासर्पभृतमास्य त्रिलघुम् सर्वादाते अपि देवेश्वस्तु यदश्वस्य क्रविशो मक्षिकासु यद्वा स्वरो स्वसितो रिक्तमस्ति धृतयाश्रमतर्यन्नखेषु सर्वादाते अपि देवेश्वस्तु यदोवध्यमतरस्यापवादय आमस्य क्रविशो गन्धो अस्ति स्मृतादच्छमिदारः कृण्वन्तोदमेधकौशदपाकम् वदन्तो यत्तेकाद्वालग्निना पच्यमानालभिजोरन्यहदस्यापधावति मा दद्धोम्यावाशन्मादिनेषु देवेभ्यस्तनुषद्भ्यो रादमस्तु ये वाजिनम् परिपश्यन्ति भक्मय्य ईमाहस्वरभिर्निर्हरेति ये चार्वदामागुंसभिक्षामुपासत उतो देशामभिगोर्तिर्णयन्वतो यन्नेक्षणम् महकस्पतन्या उभायापात्राणि योष्ण आसेतनानि भूष्मन्याभिधानादरो नामङ्गाः सोनाभूषन्दिश्वम् निक्रमणम् निषादनम् विवर्तनम् यच्च पद्मीशमद्वदः यच्च भवो यच्च घासिम् ॐ